वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः। ॐ ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ। शुभशोभने मुहूर्ते आद्ये ब्राह्मणे द्वितीये परार्धे विष्णुपदे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमचरणे अष्टाविभक्तिकयुगे भरतवर्षे भरतखण्डे जम्बूद्वीपे जम्बूद्वीपे दण्डकारण्ये देशे दण्डकारण्ये देशे गोदावरी गोदावरी दक्षिणातीरे दक्षिणातीरे शालिवाहनशके शालिवाहनशके 1944 1944 बौद्धावतारे बौद्धावतारे अस्मिन् अस्मिन् वर्तमाने वर्तमाने शुभकृतनाम संवत्सरे शुभकृतनाम संवत्सरे दक्षिणायने दक्षिणायने वर्ष ऋतु वर्ष ऋतु श्रावणमासे श्रावणमासे कृष्णपक्षे कृष्णपक्षे सोमवारदिवसे सोमवारदिवसे चतुर्थी तिथि चतुर्थी तिथि शुभयोगे शुभयोगे शुभकरणे शुभकरणे एवं एवं गुणं गुणं विशेषाणां विशेषणां विशिष्टायां विशिष्टायां ಮಮ ಮಮ ನಿಮ್ಮ ಹೆಸರು ಹೇಳ್ಬೋದು। परमेश्वर प्रीत्यर्थम् अस्माकं सहकुटुम्बानां क्षेम, धैर्य, विजय, आरोग्य, शौर्य, अभिवृद्धि, नानाप्रस्तुत्यर्थं समस्त सर्वमङ्गल प्राप्तिरस्तु। ಗಣಪತಿ ಅಥರ್ವ ಶಿಷ್ಯ ತೆಗೆದಿದೆ। ರೆಡಿ ಇದೆನಾ? ಹೌದು। ಓಂ। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राभ्यामन्वितं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामध्योदधारिणम् अमृतेनाप्लुतं हृष्वमुमा देहार्धधारिणम् दिव्यसिंहासनासीनं दिव्यभोगसमन्वितम् दिग्देवता समायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। आराधितो मनुष्यस्त्वं सिद्धैर्देवासुरादिभिः, आराधयामि भक्ता त्वां मां गृहाण महेश्वर। अग्निकाण्ड ऋषिः। अघोर घोराश्चेति बीजशक्तयः, चकारश्चेति कीलकम्, श्रीरुद्रो देवता, रुद्रप्रीत्यर्थे न्यासे विनियोगः। अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः। उदित एव तीर्थे स्नात्वोदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा तस्य दक्षिणा प्रत्यग्देशे तन्मुखं स्थित्वा आत्मानि देवता स्थापयेत्। ॐ प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाहोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु। नयनयोश्चन्द्रादित्यौ तिष्ठेताम् अकर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयो शिवा शङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतो ज्वालामाला परिवृता।